स्वदाश्रयात् तमेव शुच्यताम् तत्तदीतां तदेन्द्रवम् ओमेनमोदजं मञ्चचक्रादिवर्णैश्चजः तमेव भवनर्दिञ्च चक्रुद्वन्निकर्मजः ततो देव विनिर्जोतपश्वज्जापराजितः वीगतिकालस्ति धनस्तैभं सर्वनिराकृतः महासुरद्भक्तां देवीं संस्मरन्तपराजितं तयास्माकं वरदत्वयोतपस्नुसितागिनः भवदं न शयिष्यामि तत्सतत्परमाभव इति विद्वामतिमिदिव्यमबन्धुं नगेश्वरं जगत्सत्कृतदेवीं विष्णुमायानिदृष्टं जग्भवाच नमो देव्यै महादेव्यै शिवायै शततं नमः नमः पक्विदै वज्रायै नियताश प्रणताश्वतं रुद्रायै नमो नित्यायै वज्रदत्रै नमो नमः ज्योत्स्नायै चन्द्रोपनै सखायै शततं नमः कल्याणै प्रमताभिद्वै सिद्धै कर्म नमो नमः नैते विद्वितां लक्ष्मै सावर्णैते नमो नमः दुर्गायै दुर्गपरायै स्वारायै सर्वकारिण्यै क्रतुवै तदैव कृष्णायै धूम्रायै शततं नमः अतिशम्मातिरुद्रायै नमस्तस्यै नमो नमः नमो जगदवतिष्ठायै दिव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चतुर्थे विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु हृदयरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु ज्ञातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मितरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मत्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठाते भूतमञ्चोपदेशु या भूतेषु सततं तस्यै वक्त्यै नमो नमः एति रूपेण चित्तमेकदात्मोस्थिताय नमस्तस्यै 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 नमो नमः श्रोतासुरै पूर्वं विष्णुसंश्रया तत्तासरण्येन दैरसेविता करोतु सानोतुते दूरेश्वरी सुवानि भद्राणि यन्तु सावद या सम्प्रदं चत्वदवित्तदाभिदौ
भस्माभिषिता च सूर्यमेवश्यते या च स्मृता तत्क्षणमे वहन्ति न सर्वाभूतभक्ति विनम्रमूर्तिभिः ऋषिर्वाच एवं स्तवादि युक्तानां देवानां तत्र भगवत्